श्रीगणेशाय नमः। अथ श्रीगणेशपञ्चचामरस्तोत्रम्। ललाटपट्टलुण्ठितामलेन्दुरोचिरुद्भटे वृतातिवर्चरस्वरोत्सरत्किरीटतेजसि फटाफटत्फटत्स्फुरत् फणाभयेन भोगिनां शिवाङ्कतः शिवाङ्कमाश्रयच्छिशौरतिर्मम। अदभ्रविभ्रमभ्रमद्भुजाभुजङ्गफुत्कृतिर्निजाङ्कमानिनीशतो निशम्यनन्दिनः पितुः त्रसत्सु सङ्कुचन्तमम्बिकाकुचान्तरं यथा विशन्तमद्य बालचन्द्रभालबालकं भजे। विनादिनन्दिने सविभ्रमं पराभ्रमन्मुख स्वमातृवेणीमागतांस्तनं निरीक्ष्य सम्भ्रमात् भुजङ्गशङ्कया परेत्यपित्रमङ्कमागतं ततोऽपि शेषफुत्कृतैः कृतातिचित्कृतं नुमः। विजृम्भमाणनं विघोरघोणभुर्भुरध्वनिप्रहासभासिताशमम्बिकासमृद्धिवर्धिनम् उदित्वरप्रसृत्वरक्षरत्तरप्रभाभर प्रभातभानुभास्वरं भवस्वसम्भवं भजे। अलङ्गृहीतचामरामरीजनातिबीजन प्रवातलोलितालकं नवेन्दुभालबालकं विलोलदुल्ललल्ललामशुण्डदण्डमण्डितं सतुण्डमुण्डमालिवक्रतुण्डमीड्यमाश्रये। प्रफुल्लमौलिमाल्यमल्लिकामरन्दलेलिहा मिलन्निलिन्दमण्डलीच्छलेन यंस्तवीत्यलं त्रयी समस्तवर्णमालिकाशरीरिणीवतं सुतं महेशितुर्मतङ्गजाननं भजाम्यहम्। प्रचण्डविघ्नखण्डनैः प्रबोधने सदोद्धुरः समर्थिसिद्धिसाधना विधानबन्धुरः सबन्धुरस्तु मे विभूतये विभूतिपाण्डुरः पुरःसरः सुरावलेर्मुखानुकारिसिन्धुरः। करालशैलबालिकालकान्तकान्तचन्द्रमोजकान्तिसौधमाधयन् मनोनुराधयन् गुरो सुसाध्यसाधवन्धियां धनानि साधयन्नयन्नशेषलेखनायको विनायको मुदेस्तु नः।
रसाङ्गयुम्नवेन्दुवत्सरे शुभे गणेषु तु स्थितौ गणेशपञ्चचामरं व्यधादुमापतिः पतिः कविव्रजस्य यः पठेत् प्रतिप्रभातकं स पूर्णकामनो भवेद्विभावननप्रसादभाग्विभावननप्रसादभाग्।